सप्तमं श्लोकं पठामः। न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः। स्वरूपावबोधो विकल्पा सहिष्णुः तदेको वशिष्ठः शिवः केवलोऽहम्। पूर्वपक्षिणा उपदेशस्य आनर्थक्यम् इति दोषः अभिहितः। तत्र सिद्धान्तिना पृष्टं किं परमार्थतः प्रयोजनं नास्ति इति उपदेशानर्थक्यं वा उत प्रतीतितोपि प्रयोजनं नास्ति इति उपदेशानर्थक्यं वा इति। तत्र आद्ये इष्टापत्तिः इत्येतत् श्लोकस्य पूर्वार्धेन उच्यते। परमार्थतः उपदेशस्य फलं नास्ति इत्येतत् अस्माकमपि इष्टम् एव। कुतः? परमार्थतस्तु उपदेश एव नास्ति। उपदेशः एव नास्ति इति चेत् तस्य फलं नास्ति इत्येतत्र कोऽपि हानिर्नास्ति। तदेव पूर्वार्धेनोक्तं न शास्ता न शास्त्रं न शिष्यो न शिक्षा। शास्ता शास्ता नाम उपदेशकर्ता गुरुः। उपदेष्टा गुरुः परमार्थतो नास्ति। परमार्थतः गुरुः शिष्यः इत्यादिकं किमपि परमार्थतो नास्ति। शास्त्रं न, शास्त्रम् इत्युक्ते उपदेशकरणम्, उपदेशस्य करणं शास्त्रम् इत्युच्यते। यत् अनुसृत्य उपदेशः क्रियते तत् शास्त्रमपि परमार्थतो नास्ति। न शिष्यः, शिष्यः नाम उपदेशस्य कर्म यस्मै उपदिश्यते तादृशः शिष्योऽपि परमार्थतो नास्ति। नाम कस्यचित् शिष्यत्वम् अपि पारमार्थिकं न भवति इत्यभिप्रायः। कस्यचित् गुरुत्वं वा कस्यचित् शिष्यत्वं वा पारमार्थिकं न भवति। अत्र शिष्यः नास्ति इत्युक्ते
शिष्यस्य स्वरूपम् एव नास्ति इति न अभिप्रायः। शिष्यस्य स्वरूपं यत् ब्रह्म तत्तु अस्ति, किन्तु शिष्यत्वेन तस्य मिथ्यात्वं वर्तते इत्येव अभिप्रायः। कदाचित् वेदान्तं शृण्वन्तो जनाः एवं मन्यन्ते, वयमेव मिथ्या इति। वयं मिथ्या न अस्माकं यत् संसारित्वं वर्तते तन्मिथ्या, अस्माकं यत् जीवत्वं वर्तते तन्मिथ्या। अत्र गुरुः मिथ्या इत्युक्ते कस्यचित् गुरुत्वं यद्वर्तते तन्मिथ्या इत्यभिप्रायः। न शिष्यः न शिक्षा, शिक्षा नाम उपदेशक्रिया, उपदेशक्रिया अपि मिथ्या एव। सर्वापि क्रिया मिथ्या इति चेत् उपदेशक्रिया अपि मिथ्या एव स्यात्। न च त्वं न चाहं न चायं प्रपञ्चः त्वं श्रोता, त्वं नाम श्रोता, यः वेदान्तस्य उपदेशं शृणोति तादृशः श्रोता अपि मिथ्या, नाम तस्य श्रोतृत्वं मिथ्या इत्यभिप्रायः। तस्य आत्मा मिथ्या इति न अभिप्रायः। अहं वक्ता अपि मिथ्या एव, नाम वक्तृरूपेण अहं नास्मि, मम वक्तृत्वं मिथ्या। अयं प्रपञ्चः अपि न, अयं प्रपञ्चोऽपि निषिध्यते। अयम् इति इत्युक्ते सर्वप्रमाणसन्निधापितः प्रपञ्चः। प्रायः अयम् इति यत् प्रत्यक्षेण ज्ञायते तत् अयम् इति व्यवह्रियते प्रायेण, किन्तु अत्र न केवलं प्रत्यक्षेण सन्निधापितः प्रपञ्चः, अपि तु सर्वप्रमाणसन्निधापितः प्रपञ्चः अयम् इत्यस्मिन् अन्तर्भवति। सर्वोऽपि प्रपञ्चः प्रत्यक्षेण न सन्निधाप्यते, नाम प्रत्यक्षेण न ज्ञायते। प्रपञ्चस्य केचन अंशाः अनुमानादिभिर्ज्ञायन्ते, केचन अंशाः शास्त्रप्रमाणेन ज्ञायन्ते। तस्मात् सर्वैरपि प्रमाणैः यः प्रपञ्चः सन्निधाप्यते, नाम यः प्रपञ्चः बोध्यते, सः प्रपञ्चः। प्रपञ्चः इत्युक्ते देहेन्द्रियादिः अर्थः इत्यभिप्रायः। देहः अपि प्रपञ्चे एव अन्तर्भूतः। इन्द्रियादिः, इन्द्रियाणि, विषयाश्च, इन्द्रियाणां विषयाश्च प्रपञ्चः इत्यनेन अभिहिताः भवन्ति। नास्ति इत्यर्थः। न इत्युक्ते परमार्थतो नास्ति इत्यभिप्रायः। तत्र नञ् वर्तते। नञ्, नञः अर्थः
परमार्थतो नास्ति इति। यदि प्रपञ्चः एव परमार्थतो नास्ति तर्हि उपदेशः अपि परमार्थतो नास्ति, संसारः अपि परमार्थतो नास्ति। यदि संसारः एव परमार्थतो नास्ति, एवं सति संसारनिवृत्तिरूपं प्रयोजनम् अपि परमार्थतो न भवेत्। एवं चेत् उपदेशस्य पारमार्थिकं किमपि प्रयोजनं नास्ति इत्यत्र अस्माकं कापि हानिर्नास्ति। वयमपि तदेव इच्छामः, परमार्थतः उपदेशस्य प्रयोजनं किमपि न प्राप्यते इत्येतदेव अस्मदिष्टम् इति प्रथमः पक्षः नाम परमार्थतः फलाभावः इति पक्षः अस्माकम् इष्टः इति निरस्तः। इदानीं द्वितीयः पक्षः किं प्रतीतितोऽपि फलाभावम् अभिप्रैषि वा इति यत् सिद्धान्तिना पूर्वपक्षिणं प्रति पृष्टमासीत्, तत्र इदमुच्यते। द्वितीयं निराकरोति। श्लोकस्य द्वितीयार्धेन द्वितीयः पक्षः नाम प्रतीतितोऽपि फलं नास्ति इति यः पक्षः आसीत् सः पक्षः निराक्रियते। नाम प्रतीतितोऽपि फलं नास्ति इति पूर्वपक्षिणा वक्तुं न शक्यते। प्रतीतितः फलं वर्तते इत्येतदेव सिद्धान्तिना उच्यते। द्वितीयं निराकरोति। स्वरूपावबोधो विकल्पासहिष्णुः इति। स्वरूपावबोधः नाम स्वरूपस्य प्राप्तिः इत्यभिप्रायः। स्वरूपभूतस्य परिपूर्णानन्दस्य प्राप्तिः संसारनिवृत्तिपूर्विका स्वरूपानन्दस्य प्राप्तिः। तत्र विकल्पः न कर्तुं शक्यते। अस्ति वा नास्ति वा इत्यादयो विकल्पाः तत्र कर्तुं न शक्यन्ते। इत्येव विकल्पासहिष्णुः इत्यस्य अभिप्रायः। स्वरूपावबोधः नाम ज्ञानस्य यत् प्रातीतिकं फलं विदुषा अनुभूयते तत् प्रातीतिकं फलमेव स्वरूपावबोधशब्देन निर्दिश्यते। तत् प्रातीतिकं फलम् अस्ति वा नास्ति वा, कथं भवति, एवं वा तथा वा इत्यादयः विकल्पाः तत्र कर्तुं न शक्याः। विकल्पासहिष्णुः विकल्पं न सहते। इदमेव प्रपञ्चते। अयमर्थः अस्य स्वरूपावबोधो विकल्पासहिष्णुः इत्यस्य अयम् अभिप्रायः।
तस्य अभिप्रायः इदानीं विव्रियते। यद्यपि अविद्यानिवृत्तिः आत्मा अनात्मा वा इत्यादि विकल्पने किमपि फलं निरूपयितुं न शक्यते, तथापि स्वरूपावबोधः विज्ञानफलम् अनुभूयते। यद्यपि युक्त्या विचार्यमाणे किंचित् फलं निरूपयितुं न शक्यते, उपदेशस्य वा तज्जनितस्य ज्ञानस्य वा किमपि फलं युक्त्या विचार्यमाणे निरूपयितुं न शक्यते। तदेव व्याख्यात्रिणा उच्यते, यद्यपि अविद्यानिवृत्तिः, या अविद्यानिवृत्तिः प्रयोजनरूपेण अभिप्रेता सा अविद्यानिवृत्तिः आत्मा वा अनात्मा वा इत्यादि विकल्पने सति, एवं विकल्पने कृते सति तस्य किमपि फलं निरूपयितुं न शक्यते। कुतः इति चेत् उभयथापि न उपपद्यते। अविद्यानिवृत्तिः आत्मा इत्युक्तेपि कश्चन दोषो वर्तते, अविद्यानिवृत्तिरनात्मा इत्युक्तेपि दोषो वर्तते। इत्यतः युक्त्या तस्य किमपि फलं निरूपयितुं न शक्यते। तथापि यद्यपि युक्त्या फलं निरूपयितुं न शक्यते, तथापि फलं नास्तीति वक्तुं न शक्यते। कुतो नास्तीति वक्तुं न शक्यते इति चेत् स्वरूपावबोधः विज्ञानफलम् अनुभूयते। विज्ञानस्य फलं स्वरूपावबोधः नाम परिपूर्णानन्दरूपस्वरूपावाप्तिः, स्वरूपस्य अवाप्तिः, आनन्दस्य प्राप्तिः, संसारनिवृत्तिपूर्विका आनन्दस्य प्राप्तिः फलं विद्वद्भिरनुभूयते। यदा किंचित् प्रत्यक्षेण अस्माभिरनुभूयते, तद्विरोधितया केनचित् युक्तेः प्रयोगः कर्तुं न शक्यते। स्वानुभूत्यनुसारेण एव युक्तेः प्रयोगः करणीयो भवति। विरुद्धा युक्तिः केनचिदभ्युपगन्तुं न शक्यते। तत्र कश्चन दृष्टान्तो वर्तते। कश्चन देवदत्तनाम पंगुरासी, पंगुः देवदत्तः, तस्य पादौ न स्तः, तादृशः देवदत्तः स्वयमेव चलित्वा क्वचित् गन्तुं न शक्नोति। तादृशं देवदत्तं तस्यैव गृहे कश्चन अन्यः अस्ति। तस्मिन्नेव गृहे वा तस्मिन्नेव ग्रामे वा तस्मिन्नेव ग्रामे कश्चन अन्यः वर्तते, यज्ञदत्तः इति। यज्ञदत्तः प्रत्यक्षेण तु देवदत्तस्य मित्रम् इव व्यवह्रियमाणः देवदत्तस्य शत्रुरेव आसीत्। प्रत्यक्षेण तु मित्रम् इव व्यवह्रियते स्म, किन्तु वस्तुतः सः देवदत्तं द्विषन् आसीत्। तादृशः यज्ञदत्तः कदाचित् चिन्तितवान्, अयं देवदत्तः अस्मिन् ग्रामे वसति चेत् मम कष्टो भविष्यति, तस्मादेतं देवदत्तम् अहं क्वचित्
निर्जने अरण्ये नीत्वा तत्र परित्यज्य प्रत्यागच्छामि यतः सः स्वयमेव ततः प्रत्यागन्तुं न शक्नुयात् तत्रैव म्रियेत इति व्यचिन्तयत् एवं विचिन्त्य सः कदाचित् देवदत्तं वहन् अरण्यम् अनयत् अरण्यम् अवहत् तत्र अरण्ये कस्मिंश्चित् निर्जने प्रदेशे यत्र कोऽपि न आगच्छेत् तादृशे प्रदेशे स्थापयित्वा प्रत्यागच्छत्। किञ्चित् दिनानन्तरं तस्य तु निश्चयः आसीत् देवदत्तः इतः परं कदाचिन्न प्रत्यागमिष्यतीति तस्य निश्चयः एव आसीत्। किन्तु कानिचित् दिनानन्तरं सः पश्यति देवदत्तः तस्य पुरतः एव तिष्ठति। पुरतः एव तिष्ठमानं तिष्ठन्तं देवदत्तं सः पश्यति। यदा सः प्रत्यक्षेण देवदत्तम् अनुभवति तदा तत्र देवदत्तः कथम् आगन्तुं शक्नोति? स्वयमेव तु चलित्वा आगन्तुं न शक्नोति। देवदत्तः स्वयमेव आगतवान् वा अन्यस्य साहाय्येन आगतवान् वा इति विकल्प्य विचारस्य प्रयोजनं नास्ति। देवदत्तः स्वयमेव आगतवान् वा केनचित् साहाय्येन आगतवान् वा स्वयमेव आगन्तुं न शक्नोति। कुतः? देवदत्तः पङ्गुः इति स्वयमेव आगच्छति इत्येतत् न युज्यते, नोपपद्यते। अन्यस्य साहाय्येन आगतवान् वा इति द्वितीयः विकल्पः। अन्यस्य साहाय्येनापि आगन्तुं न शक्नोति। कुतः? स तु निर्जनः प्रदेशः, तत्र अन्यस्य साहाय्यं न लब्धुं शक्यते, न प्राप्तुं शक्यते। तस्मात् अन्यस्य साहाय्येनापि देवदत्तः आगन्तुं न शक्नोति। तस्मात् देवदत्तः आगतः इत्येतन्न उपपद्यते इति सः युक्त्या देवदत्तस्य अनागमनं निश्चेतुं न पारयति। कुतः? देवदत्तस्तु प्रत्यक्षेण तत्र प्रत्यक्षः सन् तिष्ठति। इत्युक्ते प्रत्यक्षविरुद्धा युक्तिः प्रयोक्तुं न शक्या इत्यभिप्रायः। यदा देवदत्तः प्रत्यक्षेण अनुभूयते तदा प्रत्यक्षानुसारेण एव युक्तेः प्रयोगः करणीयः इत्यभिप्रायः। तथापि स्वरूपावबोधो विज्ञानफलम् अनुभूयते। विज्ञानस्य फलं तु विद्वद्भिः अनुभूयते इत्यतः युक्त्या फलं नास्ति इति निश्चेतुं न शक्यते। न च एतत् कथम् इति विकल्पनीयम्। एतत् प्रयोजनं कथम् इति न विकल्पनीयम्। कुतः? सर्वद्वैतोपमर्देन विकल्पासहिष्णुत्वात्। सर्वद्वैतोपमर्देन ज्ञानेन द्वैतस्य सर्वस्यापि उपमर्दो भवति।
बाधो भवति इत्येतत् अस्माकम् अनुभवः, विदुषाम् अनुभवः। तस्मात् तत्र विकल्पस्य किमपि प्रयोजनं नास्ति। विकल्पासहिष्णुत्वात् तत्र विकल्पः कर्तुं न शक्यते। न हि दृष्टे अनुपपन्नं नाम, कुतो विकल्पः कर्तुं न शक्यते इति चेत् दृष्टे अनुपपन्नं नाम न अस्ति। यद् दृष्टं, यत् प्रत्यक्षेण अनुभूतं तत् अनुपपन्नम् इति वक्तुं न शक्यते। तथा च श्रुतिः अस्मिन्नेवार्थे, नाम श्लोकोक्ते एव अर्थे श्रुतिरपि वर्तते। इयं श्रुतिः श्लोकस्य प्रथमं पादं पूर्वार्धं, श्लोकस्य पूर्वार्धस्य समर्थनं करोति। न निरोधो न चोत्पत्तिः, परमार्थतः निरोधः अपि नास्ति, नाम प्रलयः नास्ति, उत्पत्तिरपि नास्ति, सृष्टिरपि नास्ति, न बद्धः, कश्चन संसारी अपि नास्ति, नाम संसारित्वम् अपि परमार्थतो नास्ति। न च साधकः, कस्यचित् साधकत्वम् अपि पारमार्थिकं न भवति। न मुमुक्षुः, न वै मुक्तः, कोऽपि साधनानुष्ठानेन मुक्तो भवति इत्येतदपि परमार्थतो नास्ति। इत्येषा परमार्थता, इयमेव परमार्थता, नाम परमार्थतः संसारः एव नास्ति इत्यतः तस्य निवृत्तिरपि पारमार्थिकी नापेक्षिता। तस्मात् उपदेशस्य पारमार्थिकं किञ्चित् फलं कल्पयितुं न शक्यते। अपि च एतत् सर्वं प्रातीतिकम् एव, संसारः प्रातीतिकः एव भवति इत्यतः तस्य प्रातीतिके एव निवृत्तिः अस्मदिष्टा भवति। ब्रह्म वा इदमग्र आसीत् तदात्मानम् एवावेत् अहं ब्रह्मास्मीति तस्मात् तत्सर्वमभवत् इत्याद्याः। ब्रह्म वा इदम् अग्रे आसीत्, ब्रह्म वै इदम् अग्रे आसीत्। अग्रे नाम प्राग्बोधादित्यभिप्रायः। ज्ञानात् पूर्वम् अपि इदं ब्रह्म एव आसीत्। यत् संसारित्वेन अभिमतम् अज्ञानिना, वस्तुतः तत् ज्ञानात् पूर्वमपि ब्रह्मैव आसीत्। इत्युक्ते तस्य पारमार्थिकी मुक्तिः इति नास्ति। ज्ञानात् पूर्वमपि ब्रह्मैव आसीत्, तत् आत्मानम् एव अवेत्, तत् ब्रह्म एव आत्मानम् अवेत्, अजानत्, अजानीत्। अहं ब्रह्मास्मीति, अहं ब्रह्मास्मि इति
तस्मात् तत्सर्वमभवत् इत्याद्याः श्रुतयः अपि ज्ञानस्य आत्मविज्ञानस्य पारमार्थिकं किमपि फलं नास्ति इत्यत्र प्रमाणानि भवन्ति। प्रातीतिकम् एव आत्मज्ञानस्य फलं न तु पारमार्थिकं किमपि प्रमाणं नास्ति इत्यत्र एतादृश्यः श्रुतयः प्रमाणानि भवन्ति। पूर्वम् अपि ब्रह्मस्वरूपस्यैव सतः जीवस्य ज्ञानात् ब्रह्मभावं दर्शयति। पूर्वम् अपि ब्रह्मस्वरूपस्यैव सतो जीवस्य, जीवः पूर्वम् अपि ब्रह्मस्वरूप एव आसीत्, ज्ञानात् तस्य ब्रह्मभावः प्राप्यते। ब्रह्मणः एव ब्रह्मभावः ज्ञानेन प्राप्यते इति चेत् पारमार्थिकं किमपि फलं नास्ति। परमार्थतः पूर्वम् अपि ब्रह्म, ज्ञानादूर्ध्वम् अपि ब्रह्मैव इत्येव परमार्थता। नाम पारमार्थिकं किमपि फलं ज्ञानं न आपादयति, उत्पादयति। किन्तु प्रतीतितः पूर्वं यः संसारः आसीत् तस्य निवृत्तिः ज्ञानेन क्रियते इति प्रातीतिकमेव तस्य फलम्। इदं फलं तु विद्वद्भिरनुभूयते इत्यतः युक्त्या तस्य निरासः कर्तुं न शक्यते इति श्लोकस्य तात्पर्यम्। इदानीम् अग्रिमस्य श्लोकस्य अवतारग्रन्थः आरभ्यते। ननु आत्मनः स्वप्रकाशचैतन्यरूपत्वे सर्वदा भासमानत्वेन जाग्रत्स्वप्नसुषुप्त्यादिव्यवस्था कथम्? आत्मा स्वप्रकाशचैतन्यरूपः इत्येतत् वेदान्तिभिर्निश्चितम्। यदि आत्मा स्वप्रकाशचैतन्यरूपः तदा आत्मा सर्वदा भासमानः एव तिष्ठेत्। सर्वदा भासमानत्वेन सर्वदा एकरूपेण आत्मा भासते। यदा आत्मा एकरूपेण सर्वदा भासते तदा तस्य आत्मनः तिस्रः अवस्थाः कथं भवितुं शक्यन्ते? जाग्रत्स्वप्नसुषुप्त्यादिव्यवस्था, जाग्रदवस्था, स्वप्नावस्था, सुषुप्त्यवस्था इत्यादीनां व्यवस्था कथं सिद्ध्येत्? व्यवस्थानाम् अभेदेन व्यवस्थितिः। इयं जाग्रदवस्था, इयं स्वप्नावस्था इति अवस्थाभेदः कथं भवितुमर्हति? यदि आत्मा स्वप्रकाशः तर्हि आत्मा एकरूपः एव तिष्ठेत्। तस्य अवस्थाभेदः कथम् उपपादयितुं शक्यते इति प्रश्नः।
न च भ्रान्त्यैव व्यवस्थेति वाच्यम्। इदानीं सिद्धान्ति तस्य समाधानत्वेन वदेत् भ्रान्त्या अवस्थात्रयं भवति इति। तदा पूर्वपक्षी ब्रूते भ्रान्त्या एव व्यवस्था इति न वाच्यम्। अवस्थात्रय व्यवस्था भ्रान्त्या एव भवति इति वक्तुं न शक्यते। कुतः तथा सति सर्वस्य एव स्वप्नत्वापत्तिः इति चेत् यदि अवस्थात्रयम् अपि भ्रान्तिः तर्हि तिसृणामपि अवस्थानां स्वप्नत्वम् एव स्यात्। कुतः भ्रान्तिः इत्युक्ते स्वप्नमेव। स्वप्नावस्थायाम् एव वयं भ्रान्तिविषयं पश्यामः। अविद्यमानान् विषयान् पश्यामः। यदि तिस्रः अपि अवस्थाः भ्रान्तयः एवं चेत् तिसृणामपि अवस्थानां स्वप्नत्वम् एव स्यात्। स्वप्नापेक्षया जाग्रतः सुषुप्तेश्च कोऽपि विशेषः न स्यात्। नाम इयम् अवस्था स्वप्नावस्था इति कुतः उच्यते इति चेत् तत्र ये विषयाः अनुभूयन्ते ते भ्रान्तिविषयाः कल्पितविषयाः इत्यतः इयमवस्था स्वप्नम् इत्यस्माभिरभ्युपगम्यते। यदि जाग्रदवस्था अपि भ्रान्तिरेव तर्हि जाग्रदवस्थायाः स्वप्नस्य च विशेषः न स्यात्। जाग्रदवस्था अपि स्वप्नमिति वक्तव्यं भवेत्। तथैव सुषुप्तिरपि यदि भ्रान्तिः तर्हि सुषुप्तिरपि स्वप्नमेव स्यात्। सुषुप्तेः स्वप्नस्य च वैशिष्ट्यं न स्यात्, भेदो न स्यात् इति पूर्वपक्षिणः आशयः। तदा सिद्धान्ती ब्रूते न एवं न। कुतः लक्षणतः त्रयाणामपि स्वप्नत्वे अपि प्रतिभासतः अविद्याकृतविशेषसम्भवात् सदसद्विलक्षणत्वेन च सविशेषत्वात् व्यवस्थोपपत्तेः। इदानीं सिद्धान्ती एकदेशेन पूर्वपक्षिणा उक्तम् अङ्गीकरोति। लक्षणतस्तु त्रयाणामप्यवस्थानां त्रयाणामपि नाम जाग्रत् स्वप्न स्वप्नजाग्र सुषुप्त्यादीनां त्रयाणामपि अवस्थाविशेषाणां स्वप्नत्वे अपि त्रयाणामपि स्वप्नत्वं वर्तते। नाम तिसृणामप्यवस्थानां स्वप्नत्वम् एव लक्षणया वर्तते, लक्षणतः वर्तते। लक्षणतः इत्युक्ते स्वरूपतः इत्यभिप्रायः। लक्षणतः इत्यस्य व्याख्यानम् आविद्यकत्वादिरूपेण इत्यर्थः। आविद्यकत्वं तिसृणामप्यवस्थानां समानम्। सुषुप्त्यवस्था अपि अविद्यया भवति, जाग्रदवस्था अपि अविद्यया भवति, स्वप्नावस्था अपि अविद्यया एव भवति। इत्येतत्तु तिसृणामप्यवस्थानां तुल्यम्।
इत्यतः स्वप्नस्य लक्षणं तिसृष्वप्यवस्थासु वर्तते इत्यतः क्वचित् श्रुतौ अपि त्रयाणामपि स्वप्नत्वम् अभिहितं वर्तते। यथा काचन श्रुतिः त्रयमप्येतत् स्वप्नं सुषुप्तं मायामात्रं त्रयः स्वप्नाः इति श्रुतिर्वर्तते। अस्यां श्रुतौ त्रयाणामपि तिसॄणामपि स्वप्नत्वमुक्तं वर्तते। नाम लक्षणतः तिसॄणामप्यवस्थानां कल्पितत्वं वर्तते, मिथ्यात्वं वर्तते इत्यभिप्रायः। लक्षणतः त्रयाणामपि स्वप्नत्वे अपि प्रतिभासतः, किन्तु प्रतिभासतः तेषां भेदो वर्तते। अवस्थाविशेषाणां मध्ये भेदो वर्तते। प्रतिभासतः अविद्याकृतविशेषसम्भवात्, अविद्याकृतः एव विशेषः वर्तते तिसृणामप्यवस्थानाम्। अवस्थानां ये भेदाः सन्ति ते भेदाः अपि अविद्याकृताः एव। इदानीं तत्र चोद्यं भवेत्, तत्र विशेषः कथं भवितुमर्हति, भेदः कथं भवितुमर्हति इति। कुतः इति चेत् सति विशेषः वेदान्तिभिः नाभ्युपेयते। सत् निर्विशेषम् इति वेदान्तिभिरभ्युपेयते। सतः विशेषाः अस्माभिर्नाङ्गीक्रियते। सत्तु एकमेवाद्वितीयं, तत्र विशेषः नास्ति, भेदः नास्ति। असतः अपि भेदः वक्तुं न शक्यते। असत् अभावः, अभावे भेदः अस्माभिर्वक्तुं न शक्यते। कुतः अभावस्य कोऽपि विशेषः नास्ति। अयं महान् अभावः, अयं तु लघुः अभावः, अयं तु दीर्घः अभावः इति अभावस्य वा असतः वा विशेषः वक्तुं न शक्यते। यत् असत् तत्र कोऽपि विशेषः नास्ति। यथा वन्ध्यापुत्रः, वन्ध्यापुत्रस्य विशेषः अयं दीर्घः वन्ध्यापुत्रः, अयं ह्रस्वः वन्ध्यापुत्रः इति वक्तुं न शक्यते। नाम असतः भेदः अपि कल्पयितुं न शक्यते। एवं चेत् अवस्थानां भेदः कथं युज्यते इति पूर्वपक्षी पृच्छेत्। तदा सिद्धान्ती ब्रूते सदसद्विलक्षणत्वेन च सविशेषत्वात्। तिस्रः अपि अवस्थाः सदसद्विलक्षणाः भवन्ति। नापि सत् नापि असत्। सतः विशेषः नास्ति, असतोपि विशेषः नास्ति, किन्तु सदसद्विलक्षणस्य विशेषाः भवितुमर्हन्ति, भेदाः भवितुमर्हन्ति। कुतः सदसद्विलक्षणस्य अविद्याकल्पितत्वात् आविद्यकत्वात् तत्र
अविद्ययाः कल्पिताः भेदाः अपि युज्यन्ते एव इत्यभिप्रायः। सदसद्विलक्षणत्वेन च सविशेषत्वात् सदसद्विलक्षणत्वात् अवस्थात्रयाणां सविशेषत्वम् उपपद्यते, भेदवत्वम् उपपद्यते इत्यतः जाग्रदादीनां व्यवस्था अपि उपपद्यते एव। व्यवस्थोपपत्तेः परमार्थतस्तु न कापि व्यवस्था इत्याह। परमार्थतस्तु कापि व्यवस्था नास्ति। कुतः परमार्थतः तिस्रः अपि अवस्थाः न सन्त्येव। तस्मात् तत्र व्यवस्था अपि न अपेक्षिता भवति। यत्र अवस्था भेदः वर्तते तत्रैव व्यवस्था अपेक्षिता। इयं जाग्रदवस्था, अयं स्वप्नः, इयं सुषुप्तिः इति व्यवस्था करणीया भवति। किन्तु यत्र अवस्थात्रयमेव नास्ति तत्र व्यवस्थायाः काप्यपेक्षा नास्ति। कीदृशी अवस्था जाग्रदवस्था इति न वक्तव्यं भवति। इदानीं श्लोकं पठामः। न जाग्रन्न मे स्वप्नको वा सुषुप्तिः न विश्वो न वा तैजसः प्राज्ञको वा अविद्यात्मकत्वात्त्रयाणां तुरीयः तदेको वशिष्ठः शिवः केवलोऽहम्। न जाग्रन्न मे स्वप्नको वा सुषुप्तिः। मे मम जाग्रदवस्था मम नास्ति। न स्वप्नकः स्वप्नावस्था अपि मम नास्ति। न वा सुषुप्तिः सुषुप्त्यवस्था अपि मे नास्ति। न विश्वः अहं विश्वः न भवामि। तत्र अहम् इति अध्याहारः करणीयो भवति। अहं विश्वो न भवामि नाम विश्वः इत्युक्ते जाग्रदवस्थाभिमानी आत्मा विश्वः इत्युच्यते। अहं जाग्रदवस्थायाः अभिमानी विश्वः न भवामि। मम विश्वत्वं न सत्यम्। मम जाग्रदवस्थाभिमानित्वं न सत्यम्। न वा तैजसः मम तैजसत्वं न सत्यम्। न प्राज्ञको वा अहं प्राज्ञोऽपि न भवामि। सुषुप्त्यवस्थायाम् अविद्याभिमानी कारणशरीराभिमानी आत्मा प्राज्ञः इत्युच्यते। सः तत्प्राज्ञत्वम् अपि मम नास्ति। कुतो नास्ति इति चेत् अविद्यात्मकत्वात् त्रयाणाम् एतेषां त्रयाणाम् अपि अविद्यात्मकत्वात् तेषां मिथ्यात्वं। तस्मात् एतत् त्रयम् अपि
न परमार्थतो वर्तते तर्हि किं मम स्वरूपं त्रयाणां तुरीयः अहं तुरीयः चतुर्थः अवस्थात्रय साक्षी अवस्थात्रयातीतः अवस्थात्रय साक्षी तुरीयः अहं भवामि इत्यर्थः। तत्र इदानीं श्लोकस्य व्याख्यानं तत्र लयक्रमेण पौर्वापर्यव्यपदेशः अत्र जाग्रदादीनां यः पौर्वापर्यव्यपदेशो वर्तते नाम क्रमः प्रथमतः जाग्रत् ततः परं स्वप्नं ततः परं सुषुप्तिः इति यः क्रमः अत्र स्वीकृतः सः क्रमः लयक्रमेण इति अयं व्यपदेशः लयक्रमेण कृतो वर्तते। तत्र लयक्रमेण पौर्वापर्यं व्यपदेशः पौर्वापर्यम् इत्यस्य विग्रहः पूर्वञ्च अपरञ्च इति पूर्वापरे पूर्वञ्च अपरञ्च इति पूर्वापरे इतरेतरद्वन्द्वसमासः तयोर्भावः पौर्वापर्यम् इति पौर्वापर्यम् इत्यस्य विग्रहवाक्यम्। पौर्वापर्यस्य व्यपदेशः पौर्वापर्येण निर्देशः व्यपदेशः निर्देशः पौर्वापर्येण निर्देशः पौर्वापर्यनिर्देशः न पौर्वापर्येण व्यपदेशः पौर्वापर्यव्यपदेशः व्यपदेशः नाम निर्देशः पौर्वापर्यनिर्देशः लयक्रमेण कृतो वर्तते नाम जाग्रत् स्वप्ने लीयते स्वप्नं सुषुप्तौ लीयते अथवा स्थूलशरीरं सूक्ष्मशरीरे लीयते सूक्ष्मशरीरं कारणे एवं लयक्रमः वर्तते तदनुसृत्य अयं क्रमः स्वीकृतः। तथा हि इदानीं व्याख्याता सकलवेदान्तरहस्यं प्रदर्शयितुं भूमिकाम् आरचयति। अनेन श्लोकेन वेदान्तः सकलवेदान्तरहस्यं प्रदर्शयितुम् इच्छति तदर्थम् आदौ भूमिकाम् आरचयति। तथा हि इत्युक्त्वा तथा हि अस्मिन् मते पदार्थो द्विविधः दृक् दृश्यञ्च अस्मिन् मते इति मम पुस्तके वर्तते क्वचित् अस्मन्मते इत्यपि स्यात्। अस्मन्मते इति कस्यचित् पाठो वर्तते वा? अस्मन्मते अस्मिन् इत्येव अस्ति। अस्मिन् इत्यस्ति अस्मन्मते इत्यपि साधु। प्रायः नारायणी व्याख्यानस्य व्याख्यानानुसारेण अस्मन्मते इति पाठः अस्ति इति मन्ये।
अस्मिन् मते इत्युक्ते वेदान्तमते इत्यभिप्रायः। वेदान्तमते पदार्थो द्विविधः, द्विविधः पदार्थो वर्तते। पदार्थः नाम पदस्य अर्थः पदार्थः, पदाभिधेयः इत्यभिप्रायः। यत् केनचित् पदेन उच्यते, यः केनचित् पदेन अभिधीयते, सः पदार्थः इत्युच्यते। यत्किमपि वस्तु अस्माभिर्दृश्यते श्रूयते वा तत्सर्वं पदार्थ एव। कुतः सर्वस्यापि वस्तुनः वाचकः कोऽपि पदः, किमपि पदं वर्तते, तस्मात् तत् पदार्थः इत्युच्यते। पदार्थो द्विविधः, दृक् दृश्यञ्च। दृक् इति एकः पदार्थः, दृश्यम् इति द्वितीयः पदार्थः। एवं द्विविधः पदार्थः। अन्येषां वादिपरिकल्पितानां पदार्थानाम् अत्रैव अन्तर्भावात्। इदानीं कश्चन पृच्छेत्, केचन सप्तपदार्थाः इति वदन्ति, केचन षोडशपदार्थाः इति वदन्ति। नैयायिकानां षोडशपदार्थाः सन्ति। गौतमन्यायसूत्रानुसारेण षोडशपदार्थाः सन्ति। वैशेषिकाणां मते सप्तपदार्थाः सन्ति। एवं चेत् अत्र द्विविधः एव पदार्थः इति कथमुक्तः इति प्रश्नः स्यात्। तस्य समाधानम् अन्येषां वादिपरिकल्पितानां पदार्थानाम् अत्रैव अन्तर्भावात्। ये पदार्थाः अन्यैः वादिभिः परिकल्पिताः सन्ति, सप्त वा षोडश वा चतुर्विंशति वा पञ्चविंशति वा पदार्थाः अन्यैः वादिभिः परिकल्पिताः सन्ति, ते सर्वेपि पदार्थाः अत्रैव अन्तर्भवन्ति। प्रायः सर्वेपि पदार्थाः दृश्ये अन्तर्भवन्ति। दृक् तु एकः एव। दृग्भिन्नाः सर्वेपि पदार्थाः, आत्मभिन्नाः सर्वेपि पदार्थाः दृश्याः एव भवन्ति इति दृश्ये एव अन्तर्भवन्ति। तस्मात् द्वावेव पदार्थौ अस्माकम् अपेक्षितौ भवतः। तत्र दृक्पदार्थः आत्मा पारमार्थिकः एकः सर्वदा एकरूपः अपि औपाधिकभेदेन त्रिविधः ईश्वरो जीवः साक्षी च इति। तत्र नाम तयोः पदार्थयोर्मध्ये दृक्पदार्थः, यः दृक्पदार्थः सः आत्मा, सः पारमार्थिकः। अस्मन्मते दृक्पदार्थः एव पारमार्थिकः। अन्यः पदार्थः नाम दृश्यं, दृश्यं पारमार्थिकं न भवति, दृगेव पारमार्थिकः। एकः दृश्यं दृक्पदार्थः एकः एव। अन्यैः वादिभिः दृग्बहुत्वं स्वीक्रियते। अनेके आत्मानः सन्ति इति तैरुच्यते वैशेषिकादिभिः। किन्तु वेदान्तनये
एकः एव दृक्पदार्थः, सर्वदा एकरूपः दृक्पदार्थः आत्मा न व्यभिचरति, सर्वदा एकरूपस्तिष्ठति, कूटस्थः। एकरूपोऽपि औपाधिकभेदेन त्रिविधः, यद्यपि अयमेकः तथापि औपाधिकभेदेन नाम उपाधिकृतेन भेदेन त्रिविधो भवति। ईश्वरः जीवः साक्षी च इति। त्रिविधत्वम् उच्यते। ईश्वरः जीवः साक्षी च इति। इदानीमग्रे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।